समृद्धं सौभाग्यं सकलवसुधायाः किमपि तन् महेश्वर्यं लीला जनितजगतः खण्डपरशो श्रुतीनां सर्वस्वं सुकृतमथमूर्तं सुमनसां सुधासोदर्यन्ते सलिलमशिवन्नः शमयतु। दरिद्राणां दैन्यं दुरितमथ दुर्वासनरुदां द्रुतं दूरीकुर्वन् सकृदपि गतो दृष्टिसरणिम् अपिद्रागाविद्याद् द्रुमदलनदीक्षा गुरुरिह प्रवाहस्ते वारां श्रियमयमपारां दिशतु नः। उदञ्चन्मार्तण्ड स्फुटकपटहेरम्बजननी कटाक्षव्याक्षेप क्षणजनितसंक्षोभनिवहा भवन्तु त्वङ्गन्तो हरशिरसि गङ्गातनुभुवः तरङ्गाः प्रोत्तुङ्गा दुरितभयभङ्गाय भवताम्। तवालम्बादम्ब स्फुरदलघुगर्वेण सहसा मया सर्वे वज्ञा सरणिमथनीताः सुरगणाः इदानीमौदास्यं भजसि यदि भागीरथि तदा निराधारः केषाम् इह कथय हारोदिमि पुरः। स्मृतियाता पुंसाम् अकृतसुकृतानामपि च या हरत्यन्तस्तन्द्रां तिमिरमिव चन्द्रांशुसरणिः इयं सा ते मूर्तिः सकलसरसंसेव्यसलिला ममान्तः सन्तापं त्रिविधमपि पापं च हरताम्। अपि प्राज्यं राज्यं तृणमिव परित्यज्य सहसा विलोलद्वानीरं तव जननि तीरं श्रितवताम्। सुधातः स्वादीयः सलिलभरमातृप्तिपिबताम् जनानामानन्दः परिहसति निर्वाणपदवीम्। प्रभाते स्नातीनां नृपतिरमणीनां कुचतटी गतो यावन्मातर्मिलति तव तोयैर्मृगमदः मृगास्तावद्वैमा निकषतसहस्रे परिवृता विशन्ति स्वच्छन्दं विमलवपुषो नन्दनवनम्। स्मृतं सद्यस्वान्तं विरचयति शान्तं सकृदपि प्रगीतं यत्पापं झटिति भवतापं च हरति। इदं तद्गङ्गेति श्रवणरमणीयं खलु पदं मम प्राणप्रान्ते वदनकमलान्तर्विलसतु। यदन्तः खेलन्तो बहुलतरसन्तोषभरिता
न काकः नाकाधे श्वरनगरसाकाङ्क्षमनसः निवासाल्लोकानां जनिमरणशोकापहरणं तदेतत्ते तीरं श्रमशमनधीरं भवतु नः। न यस्साक्षाद्वेदैरपि गलितभेदैरवसितं न यस्मिन् जीवानां प्रसरति मनोवागवसरः निराकारं नित्यं निजमहिमनिर्वासिततमो विशुद्धं यः तत्त्वं सुरतटिनितत्त्वं न विषयः महादानेर्ध्यानेर्बहुविधवितानेरपि च यन् न लभ्यं घोराभिः सुविमलतपोराशिभिरपि अचिन्त्यं तद्विष्णो पदमखिलसाधारणतया ददानाकेनासि त्वमिह तुलनीया कथय नः। नृणामीक्षामात्राद् अपि परिहरन्त्या भवभयम् शिवायास्ते मूर्ते क इह महिमानं निगदतु अमर्षम्लानायाः परममनुरोधं गिरिभुवो विहाय श्रीकण्ठः शिरसि नियतं धारयति याम् विनिन्द्यान्युन्मत्तेरपि च परिहार्याणि पतिते रवाच्यानि व्रात्ये सपुलकमपास्यानि पिशुने हरन्ति लोकानाम् अनवरतमेनासिकीयताम् कदाप्यश्रान्ता त्वं जगति पुनरेका विजयसे स्खलन्ति स्वर्लोकाद् अवनितलशोकापरुतये जटाजुट्टग्रन्थो यदसि विनिबद्धा पुरभिदा अये निर्लोभानाम् अपि मनसि लोभं जनयताम् गुणानामेवायं तव जननि दोषः परिणतः जडानन्दान् पङ्गुन् प्रकृतिबधिरानोक्तिविकलान् ग्रहग्रस्तानस्ताखिलदुरितनिस्तारसरणिन् निलिम्पेर्निर्मुक्तान् अपि च निरयान्तर्निपततो नरानं बत्रातुं त्वमिह परमौ भेषजमसि स्वभावस्वच्छानां सहजशिशिराणामयमपाम् अपारस्ते मातर्जयति महिमा कोऽपि जगति मुदायं गायन्ति द्युतलमनवद्यद्युतिभृतः समासाद्याद्यापि स्फुटपुलकसान्द्रा सगरजा कृतक्षुद्रेणस्का नथ झटिति सन्तप्तमनसः
समुद्धर्तुं सन्ति त्रिभुवनतले तीर्थनिवहा अपि प्रायश्चित्त प्रसरणपथातीतचीरितान् नरानुरीकर्तुं त्वमिव जननि त्वं विजयसे निधानं धर्माणां किमपि च विधानं नवमुदां प्रधानं तीर्थानाम् अमलपरिधानं त्रिजगतः समाधानं बुद्धे रथ खलु तिरोधानमधियां श्रियामाधानन्नः परिहरतु तापं तव वपुः पुरोधावं धावं द्रविणमदिराघूर्णितदृशां महीपानां नाना तरुणतरखेदस्य नियतम् ममैवायं मन्तुः स्वहितशतहन्तुर्जडधियो वियोगस्ते मातर्यदिह करुणातः क्षणमपि मरुल्लिल्लालोलल् लहरिलुलिताम्भोजपटल स्खलत्पांशुव्रातत् चूरणविसरत् कौकुमरुचि सुरस्त्रीवक्षोज क्षरदगरुजम्बालजटिलं जलन्ते जम्बालं मम जननजालं जरयतु समुत्पत्तिः पद्मा रमणपदपद्मामलनखात् निवासः कन्दर्प प्रतिभटजटाजूटभवने अथायं व्यासङ्गो हतपतितनिस्तारणविधौ न कस्मादुत्कर्षस्तव जननि जागर्ति जगति नगेभ्यो यान्तीनां कथय तटिनीनां कथमया पुराणां संहर्तु सुरधुनिकपर्दोधिरुरुहे कया च श्रीभर्तुः पदकमलमक्षालिसलिलै स्तुलालेशो यस्यान् तव जननि दीयेत कविभिः विधत्तां निःशङ्कं निरवधि समाधिविधिरहो सुखं शेषेतां हरिरविरतन्नृत्यतु हरः कृतं प्रायश्चित्तेर्रलमथतपोदानयजनैः सवित्री कामानां यदि जगति जागर्ति भवति अनाथः स्नेहार्द्रां विगलितगतिः पुण्यगतिदां पतन् विश्वोद्धर्त्री गदविगलितः सिद्धभिषजं सुधासिन्धुं तृष्णा कुलितहृदयो मातरमयं शिशुः सम्प्राप्तस्त्वाम् अहमिह विदध्यासमुचितम् विलीनौ वेवेव स्वतनगरकोलाहलभरो गतादूतादूरं
क्वचिदपि परे तान् मृगयितुं विमानानां व्रातो विदलयति वीथिर्दिविशदाम् कथा ते कल्याणी यदवधिमहि मण्डलमगात् स्फुरत्कामक्रोध प्रबलतरसञ्जातजटिल ज्वरज्वालाजाल ज्वलितवपुषान्नः प्रतिदिनं हरन्तां सन्तापं किमपि मरुदुल्लासलहरी छटाचञ्चत्पाथः कणसरणयो दिव्यसरितः इदं हि ब्रह्माण्डं सकलभुवनाभोगभवनं तरङ्गैर्यस्यान्तर्लुठति परितस्तिन्दुकमिव स एष श्रीकण्ठः प्रविततजटाजूटजटिलो जलानां सङ्घातस्तव जननि तापन्हरतु नः त्रपन्ते तीर्थानि त्वरितमिह यस्योद्धृतिविधौ करं कर्णे कुर्वन्त्यपि किल कपाली प्रभृतयः इमं तं मामम्ब त्वमियमनुकम्पार्द्रहृदये पुनाना सर्वेषाम् अघमथनदर्पं दलयसि श्वपाकानां व्रातैरमितविचिकित्सा विचलिते विमुक्तानामेकं किल सदनमेनः परिषदाम् अहो मामुद्धर्तुं जननि घटयन्त्याः परिकरं तव श्लाघां कर्तुं कथमिव समर्थो नरपशुः न कोप्येतावन्तं खलु समयमारभ्य मिलितो यदुद्धारादाराद् भवति जगतो विस्मयभरः इति मामिहान्ते मनसि चिरकालं स्थितवती मयं सम्प्राप्तोऽहं सफलयितुमम्ब प्रणयनः श्ववृत्तिव्यासङ्गो नियतमथ मिथ्याप्रलपनं कुतर्केष्वभ्यासः सततपरपेशून्यमननम् अपि श्रावं मम तु पुनरेवं गुणगणान् ऋते त्वत्को नाम क्षणमपि निरीक्षेत वदनम् विशालाभ्यामाभ्यां किमिह नयनाभ्यां खलु फलम् नयाभ्यामालीढा परमरमणीया तव तनुः अयं हि न्यक्कारो जननि मनुजस्य श्रवणयो ययोर्नान्तर्यातस्तव लहरिलीला कलकलः विमाने स्वच्छन्दं सुरपुरमयन्ते सुकृतिनः पतन्ते द्राक्पापा जननि नरकान्तः परवशाः विभागोऽयं तस्मिन्
अशुभमयमूर्तो जनपदे न यत्र त्वं लीला दलितमनुजाशेषकलुषा अपिघ्नन्तो विप्रान् अविरतमुशन्तो गुरुसति पिबन्तो मैरेयं पुनरपहरन्तश्च कनकम् विहाय त्वय्यन्ते तनुमतनुदानाध्वरजुषा मुपर्यम्बक्रीडन् त्यखिलसुरसम्भावितपदाः अलभ्यं सौरभ्यं हरति नियतं यः सुमनसां क्षणादेव प्राणान् नपि विरहशस्त्रक्षतभृताम् त्वदीयानां लीला चलितलहरीणां व्यतिकरात् पुनीते सोऽपि द्रागः पवमानस्त्रिभुवनम् क्रियन्तः सन्त्येके नियतमिह लोकार्थघटकाः परे पूतान्मानः कति च परलोकप्रणयिनः सुखंशेते मातस्तव खलु कृपातः पुनरयं जगन्नाथः शश्वत् त्वयि विहितलोकद्वयभरः भवत्या हि व्रात्या दमपतितपाखण्डपरिषत् परित्राणस्नेह श्लथयितुमशक्यः खलु यथा ममाप्येवं प्रेमा दुरितनिवहेष्वम्ब जगति स्वभावोऽयं सर्वैरपि खलु यतो दुष्परिहरः प्रदोषान्तर्नृत्यत् पुरमथनलीलोद्धृतजटा तटाभोगप्रेङ्खल् लहरिभुजसन्तानविधुतिः बिलक्रोडक्रीडत् जलडमरुडङ्कारसुभग स्थिरोधत्तान्तापं त्रिदशतटिनीताण्डवविधिः सदैव त्वय्येवार्पितकुशलचिन्ताभरमिमं यदि त्वं मामम्ब त्यजसि समयेऽस्मिन् सुविषमे तदा विश्वासोऽयं त्रिभुवनतलादस्तमयते निराधारा चेयं भवति खलु निर्व्याजकरुणा कपर्दादुल्लस्य प्रणयमिलदर्धाङ्गयुवते पुरारेः प्रेङ्खन्त्यो मृदुलतरसीमन्तसरणौ भवान्या सा पत्न्या स्फुरितनयनं कोमलरुचा करेणाक्षिप्तास्ते जननि विजयन्तां लहरयः प्रपद्यन्ते लोकाः कति न भवति मत्र भवति मुपाधिस्तत्रायं स्फुरति यदभीष्टं वितरसि शपेतुभ्यं मातर्मम तु पुनरात्मा सुरधुनी स्वभावादेव त्वयि यमितमनुरागं विधृतवान्
ललाटे यालोकै इह खलु सलीलं तिलकिता तमोहन्तुं धत्ते तरुणतरमार्तण्डतुलनाम् विलुम्पन्ति सद्यो विधिलिखितदुर्वर्णसरणिं त्वदीया सा मृत्स्ना मम हरतु कृत्स्नामपि शुचम् नरान्मूढांस्तत्तज जनपदसमासक्तमनसो हसन्तः सोल्लासं विकचकुसुमव्रातमिषतः पुनानः सौरभ्यै सततमलिनो नित्यमलिनान् सखायो नः सन्तु त्रिदशतटिनीतीरतरवः यजन्त्ये के देवान् कठिनतरसेवांस्तदपरे वितानव्यासक्ता यमनियमरक्ता कतिपये अहं तु त्वन्नाम स्मरणभृतकामस्त्रिपथगे जगज्जालं जाने जननि तृणजालेन सदृशम् अविश्रान्तं जन्मा वधिसुकृतजन्मार्जनकृतां सतां श्रेयः कर्तुं कति न कृतिनः सन्ति विबुधाः निरस्तालम्बानाम् अकृतसुकृतानां तु भवतीं विनामुष्मिल्लोके न परमवलोके हितकरम् पयः पीत्वा मातस्तव सपदीयातः सहचरैः विमूढे संरन्तुं क्वचिदपि न विश्रान्तिमगमम् इदानीमुत्सङ्गे मृदुपवनसञ्चारशिशिरे चिरादूनिन्द्रं मां सदय हृदये शाययचिरम् बधानद्रागेव द्रढिमरमणीयं परिकरम् किरीटे बालेन्दुं नियमय पुनः पन्नगगणे न कुर्यास्त्वं हेला मितरजनसाधारणतया जगन्नाथस्यायं सुरधुनिसमुद्धारसमयः शरच्चन्द्रश्वेतां शशिशकलश्वेतालमुकुटां करे कुम्भाम्भोजे वरभयनिरासो विदधतिं सुधाधाराकारा भरणवसनां शुभ्रमकर स्थितां त्वां ये ध्यानन्त्युदयति न तेषां परिभवः दरस्मितसमुल्लसद्वदनकान्तिपुरामृते भवज्ज्वलनभर्जिताननिशमुर्जयन्ति नरान् चिदेकमयचन्द्रिका चयचमत्कृतिं तन्वती तनोतु मम शन्तनो सपदि शन्तनो रङ्गना मन्त्रैर्मीलितमौषधैर्मुकुलितं त्रस्तं सुराणां गणे स्रस्तं सान्द्रसुधारसेर्विदलितं
गारुत्मते ग्रावभिः विचिक्षालितकालियाहितपदे स्वर्लोककल्लोलिनी त्वन्तापं तिरयाधुना मम भव ज्वालावलीढात्मनः द्यूते नागेन्द्रकृत्ति प्रमथगणफणी श्रेणिनन्दिन्दुमुख्यं सर्वस्वं हारयित्वा स्वमथपुरभिदि द्राक्पणीकर्तुकामे साकूतं हैमवत्या मृदुलहसितया वीक्षितायास्तवाम्ब व्यालोलोल्लासिवल्गल् लहरिनटघटी ताण्डवन्नः पुनातु विभूषितानङ्गरिपुत्तमाङ्गा सद्यः कृतानेकजनार्तिभङ्गा मनोहरोत्तुङ्गचलत्तरङ्गा गङ्गा ममाङ्गान्यमलीकरोतु इमां पीयूषलहरीं जगन्नाथेन निर्मिताम् यः पठेत् तस्य सर्वत्र जायन्ते सुखसम्पदः जायन्ते सुखसम्पदः जायन्ते सुखसम्पदः।